ओम भवमानसुवर्जनः पवेन विचर्षणिः यः पोता स पुनातु मा पुनन्तु मा देवजनाः पुनन्तु मनवो धिया पुनन्तु विश्व आयवः जातवेदः पवित्रमत् पवित्रेण पुनाहि मा शुक्रेण देवदीद्यत् अग्ने क्रत्वा क्रतुगुम्रतो यत्ते पवित्रमर्चिषे अग्ने विततमन्तरा ब्रह्मेण पुनेमहे उभाभ्याम् देवसवितः पवित्रेण सवेन च इदम् ब्रह्म पुनेमहे वैश्वदेवी पुनते देव्यागात् यस्यै बह्वीस्तनुवो वेदपृष्ठाः तया वदन्तः सधमाद्येषु वयज्ञस्यामपरयोरयेणाम् वैश्वानरो रश्मिभिर्मा पुनातो वातरप्राणेन शिरोमयो भूः द्यावा पृथिवी मयसापयोभिः ऋतावरे यज्ञये मा पुनेताम् बृहद्भिः सवितस्त्रिभिः परिशिष्टैर्देवमन्मभिः अग्नेदक्षैः पुनाहि मा येन देवा अपुनत येनापो दिव्यङ्गशः तेन दिव्येन ब्रह्मणा इदम् ब्रह्म पुनेमहे यः पावमानेरध्येते ऋषिभिः सम्भृतगुं रसम् सर्वगुं सपोतमश्नाते स्वदितम् मातरिष्वनाम् पावमानेर्यो अध्येते ऋषिभिः सम्भृतगुं रसम् तस्मै सरस्वते दुहे क्षेमगुं सर्प्यर्मदोदकम् पावमाने स्वस्तयने सुदुघाहि पयस्वतेः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगुं हितम् पावमानेर्दिशन्तु नः इमं लोकमथो अमुम् कामान् समर्धयन्तु नः देवैर्देवे समाभृताः पावमाने स्वस्तयनेः सुदुघाहि घृतस्तुतः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगुं हितम् येन देवा पवित्रेण आत्मानं पुनदे सदा तेन सहस्रधारेण पावमान्यपुनन्तु मा प्राजापत्यं पवित्रम् ततोऽद्यामगुं हिरण्मयम् तेन ब्रह्मविदोपयम् भूतं ब्रह्म पुनेमहे इन्द्रस्वनेते सह मा पुनातो सोमस्वस्त्या वरुणः समीच्या यमो राजा प्रवृणाभिः पुनातु मा यादवेदामोर्जयन्त्या पुनातो भूर्भुवस्वः तच्छंयोरावृणेमहे गातुं यज्ञाय गातुं यज्ञपतये देवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातु भेषजं षण्णो अस्तुद्विपदे षञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः शिशुमारानालभते पर्जन्याय मण्डूकानभ्यो मत्स्यान् नेत्राय कुलेपयान् वरुणायनाक्रान् सोमाय हग्नसानालभते वायवे बलाका इन्द्राग्निभ्यां कृञ्चान् मित्राय मद्गोन् वरुणाय चक्रवाकान् अग्नये कुटरो नालभते वनस्पतिभ्यः उलोक अग्ने सोमाभ्यां चाशान् अश्विभ्यां मयूरान् मित्रावरुणाभ्यां कपोतान् सोमाय लबानालभते मठ्ये कौलिकान्
देवानां पत्नेभ्यः कुलिका देवजामेभ्यो नय गृहपादय पारुष्टान् अह्ने पारावदानालभते रात्ये ते चापोराहोरात्रयो सन्धिभ्यो यतोः मासेभ्यो दाद्यौहान् संवत्सराय महत स्वपर्णान् भूम्या घोनालभते दरिक्षाय पाङ्क्रान् दिवेकषान् येभ्यो न कुलान् बभ्रोगानवान्तरदिशाभ्यः पशुभ्यर्ष्यानालभते रुद्रेभ्यो रुरोणादित्येभ्योऽन्यङ्गान् विश्वेभ्यो देवेभ्यः पृषतान् साध्येभ्यः कुलुङ्गान् ईशानाय परस्पदालभते मित्राय गौरान् वरुणाय महिषान् बृहस्पतय गभयाग्रस्त्वष्ट्र उष्ट्रान् प्रजापतय पुरुषान् हस्तेन आलभते वाच प्लुषे चक्षुषे मशकान् श्रोत्राय भृङ्गाः प्रजापतय च वायवे जगो मृगो वरुणाय हन्तो मेघायमाय कृष्णा मनुष्यराजाय मर्कटाः शार्दूलाय रोहितृषभाय गभये क्षिप्रश्येनाय वर्ते कानिलङ्गो क्रमे समुद्राय शिशुमारो शिववदे अस्ति मयः प्राजापत्य उलोहलक्ष्णो वृषदग्ग शस्ते धात्रे दिशाङ्कङ्को भुक्ताग्नेयी कलविङ्को लोहिता ह्यः पुष्करसादस्ते त्वाष्ट्रावाच कृञ्चाः सोमाय कुलुङ्ग आरण्यो जोनकुलशकाते पौष्टाक्रोष्टामयोरिन्द्रस्य गौरमृगः विद्वान्यङ्गः कक्षटस्तेनो मध्ये प्रतिश्रुताय चक्रवाकः सौरे बलाकाशार्गसृजयशयाण्ड कस्ते मैत्रा सरस्वत्यै शारिः पुरुषवाक् श्वाविद्भौमे शार्दूलो वृकप्रदा कुस्ते मन्यवे सरस्वते शुकः पुरुषवाक् सोपर्णः पार्जन्यो वातर्हा सोदर्वे दाते वायवे बृहस्पतय वाचस्पतय पैङ्गराजो लज अन्तरिक्षः प्लवो मद्गुर्मत्स्यस्तेन दीपतयेत्या वा पृथिवी यः कुर्मः पुरुषमृगश्चन्द्रमासो गोधा कालगाधार्वाघाटस्ते वनस्पतेनाङ्कृकवाकुः सावित्रो हग्गस वातस्य नाक्रोमकारकुलेपयस्ते कोपारस्य ह्रियै शल्यगः येण्यन्नो मण्डूको मूषिका तित्तिरस्ते सर्पाणां लोपाश आश्विन कृष्णरात्र्यै वृक्षो जतो सोशिलिकादयेतरजनाना जहगा वैष्णवी
अन्यपापोऽर्धमाशानामृष्यो मयूरस्वपर्णस्ते गन्धर्वाणामपामुद्रो मासाङ्कश्यपः रोहित्कुण्ड्रणाचे गोलत्तिकाते अप्सरसाम् मृत्यवेसितः वर्षाहोर्ऋतूनामघुक्कषो मान्थलस्ते पितॄणां बलाय जगरो वसोनां कपिञ्जलः कपोत उलोकशस्ते निररत्यैवरोणायारण्यो मेषः श्वित्र आदित्यानामष्ट्रो घृणे वान्वार्ध्रेण सस्ते पत्या अरण्यायस्रमरौद्रः वयः कोटरर्दात्यौहस्ते वाजिनां कामाय टिकः खड्गो वैश्वदेवश्वा कृष्णः कर्णो गर्दभस्तरक्षस्ते रक्षसामिन्द्राय सुकरः सिंहो मारुतः कृकलसः पिप्पका शकुनिस्ते शरव्यायै विश्वेषां देवानां पृषतः श्रादं दद्भिरवगां दन्दमूलैर्मृदं पर्ष्वैस्ते गान्धग्रष्ट्राभ्याग सरस्वत्या अग्रजिह्वं जिह्वाया उत्सादम् अवाक्रन्देन तल्लुवाजज्ञ कणाभ्यामप आस्येन वृषण माण्डाभ्याम् आदित्यान् श्मश्रोभिः पन्थानं भ्रूभ्यां यावा पृथिवे वर्तोभ्यां विद्युतं कनेन गाभ्यां शुक्लाय स्वाहा कृष्णाय स्वाहा पार्याणि पक्ष्माण्यवार्या इक्षवो वार्याणि पक्ष्माणि पार्या इक्षवः वादं प्राणेन पानेन नासिके उपयाममधरेणोष्ठेन सदुत्तरेण प्रकाशेनान्तरमनोकाशेन बाह्यन्निवेष्पं मूर्ध्नास्तनयत्ननिर्बाधेनाशनिं मस्तिष्केण विद्युतं कनेन काभ्याम् कर्णाभ्याज्ञश्रोत्रज्ञश्रोत्राभ्यां कर्णो ते दनीमधरकण्ठेनापशुष्ककण्ठेन चित्तं मन्याभिः अदितिग्रसेर्ष्णानिर्जर्जल्येन कृष्णासङ्क्रोशैः प्राणान् रेष्माणज्ञस्तुपेन मशकान् केशैरिन्द्रज्ञस्पपासा महेन बृहस्पतिज्ञ शकुनि सादेन कूर्मान् शफैराक्रमणज्ञस्थोराभ्या मृक्षलाभिः कपिञ्जलान् जवञ्जघ्नाभ्यामध्वानं बाहुभ्याञ्जाम्बिलेनारण्यमग्निमतिरुभ्याम् पोषणं द्वार्भ्यामश्विना
अग्नसाभ्याग्रुद्राग्रोराभ्याम् अग्नेः पक्षधर्वायोर्निपक्षधिरिन्द्रस्य तृतीया अग्नेः पक्षधर्वायोर्निपक्षधिरिन्द्रस्य तृतीया पञ्चचतुर्थी आदित्ये पञ्चमेन्द्रोऽन्ये षष्ठी मरुताग्नसप्तमे बृहस्पतिरष्टमे आर्यं नवमे धातुर्दशमेन्द्रस्यैकादशी वरुणस्य द्वादशी यमस्य त्रयोदशी इन्द्राग्न्याः पक्षतिः सरस्वत्यै निपक्षतिर्मित्रस्य तृतीया सोमस्य चतुर्थी निवृत्ते पञ्चम्यग्ने सोमयो षष्ठी सर्पाणाग्नसप्तमी विष्णोरष्टमी ओष्णनवमे त्वष्टर्दशमेन्द्रस्यैकादशी वरुणस्य द्वादशी यम्यै त्रयोदशी यावा पृथिव्योर्दक्षिणं पार्श्वं विश्वेषां देवानामुत्तरम् मरुताग्नस्कन्धा विश्वेषां देवानां प्रथमा केकसा रुद्राणां द्वितीयादित्यानां तृतीया वायोः पुच्छमग्ने सोमयोर्भासादौ क्रौञ्चो श्रोणिभ्यामिन्द्रा बृहस्पतिः ऊरुभ्यां मित्रा वरुणा अलगाभ्यामाक्रमणगस्थोराभ्यां बलाङ्कुष्ठाभ्याम् पोषणं वनिष्ठुनान् भागेन् स्थूलकुदया सर्पान् कुदाभिर्विकृता आन्त्रैरपोऽस्तिना मृषणमाण्डाभ्याम् वाजिनग्नशेपेन प्रजागरतसा चाषान् पित्तेन प्रदरान् वायुना कोष्माञ्छकपिण्डैः इन्द्रस्य क्रोलोदित्ये पाजस्यं दिशान् यत्र वोदित्ये भसत् जेमोतां हृदयो पशेनान्तरिक्षं पुरे तथा नभा उदर्येण चक्रवाकौ मतस्नाभ्यां दिवं वृक्काभ्यां गिरेन् प्लाशिभिः उपलान् प्लेन्हा वल्मेकान् क्लोभभिर्गौर्भिर्गुर्मान् हिराभिः स्रवन्ति हृदान् कुक्षिभ्याज्ञसमुद्रमुदरेण वैश्वानरं भस्मना பக்தி ஸ்ரத்தையாக சிட்டத்திரையின் வாயிலாக கண்ட ஸ்ரீ வெங்கடேஸ்வரா பக்தி சேனல் திருப்பதி திருச்சானூரிலிருந்து நேரலையாக ஒளிபரப்பிக் கொண்டிருக்கும் ஸ்ரீ அலர்மேலமங்கை பத்மாவதி தாயார் சமேத ஸ்ரீ போக ஸ்ரீனிவாசரின் திருக்கல்யாண உற்சவத்தை பக்தி ஸ்ரத்தையாக சின்ன திரையின் வாயிலாக கண்டு அனுபவித்துக் கொண்டிருக்கும் அன்பர்களை அன்புடன் வரவேற்கிறது. பக்தர்கள் அடியேனை மன்னித்தருள வேண்டும்.
இவ்வுலகில் புண்ணியசாலிகளே திவ்ய தம்பதிகளின் சேர்த்தியாலே கைங்கரியம் செய்வதில் இவர்களுக்கு நடந்தேறும் உற்சவாதிகளை கண்டும் சேவிக்கும்படியான பாக்கியம் கிடைக்கிறது. இப்பொழுது அலமேலமங்கத்தாயர் சமேத ஏழுமலையாண்டான், அதாவது போக ஸ்ரீனிவாசனின் திருக்கல்யாண உற்சவத்திலே விஸ்வக்சேனர் ஆராதனை, மேலே கங்கணம், இவை அனைத்தும் ஆகின. மேலே சற்றே இவளின் கருணை குணங்களை சற்றே அனுபவிப்போம். சம்பத்யந்தே பவபயேதமே பானவஸ்த்வத் பிரசாதாத் பாவாः சர்வே பகவதி ஹரோ பக்திமுக்த்வேலயந்தः யாச்சே கிம் த்வா மிகயதः சீதலோ தாரசீலாः பூயோ பூயோ திசசி மகதா மங்களானாம் பிரபந்தானு என்கிறார் சுவாமி தேசிகன். கல்யாண குணங்களில் காருண்யம், தயை என்னும்படியாக குணங்கள் நிறைந்தவள் இந்த பத்மாவதி தாயார். சம்சார சூழலிலே நாம் படும் அவத்தியங்களை கண்டால் ஒரு காலராத்திரி இருட்டு போலல்லவா உள்ளது, திக்கு முக்காட வைக்கிறது. நாம் பீதி அடைந்து தாயாரை பற்றி திருவடியை சரண் அடைந்தால் தாயாரின் அருளாலே மனது தெளிவுறுகிறது. பாப்பங்கள் துக்கங்கள் அனைத்தும் சூரியனை கண்ட இருளைப் போல அல்லது பனி போல விலகி போகிறது. திருக்கல்யாண குணங்களுக்கு இருப்பிடமான கோவிந்த மாதவனிடத்தே பக்தியை மேன்மேலும் இவள் உண்டாக்குகிறாள். நம் தாயார் பல நன்மைகளை நமக்கு மேன்மேலும் அளித்து கொண்டே இருக்கிறாள். சர்வேஸ்வரன் வெங்கடநாயகன் தன் பக்கலிலே பிரீத்தியுள்ள பக்தர்களிடத்தே பொருந்தி அனைத்து விரோதிகளையும் அழித்து கொடுக்கிறான். பக்தர்களின் விரோதிகளை அழிப்பதற்கென்றே அவதாரம் தோறும் ஜனார்தனனாக வெங்கடநாயகனுடன் சேர்ந்தே இவளும் அவதரித்து அருள்கிறாள். இவள் துணையன்றி அவதரிப்பதே இல்லை என்று சொல்லலாம். பரமை தனியாக இவள் விடுவதே இல்லை. ஆக பத்மாவதி தாயார் திருமார்பில் இருந்து கொண்டு அனைத்தையும் காக்கின்றாள். அனைவரையும் காக்கும் கருந்தெய்வம் கண்ணன் என்னால் இவள் திருமார்பில் இருந்து தாயாரின் மங்கள திவ்ய திருஷ்டியல்லாது தப்பாது என்கிறது தேறுகிறது. வாமனனாக பிரம்மச்சாரியாக குரல் வடிவாய் அவதாரம் செய்தபோது இவளின் திவ்ய திருஷ்டி மாவலிக்கு உண்டானால் தன்னால் காரியம் செய்யலாகாது என்று அன்று மாந்தோரால் தன் மார்பை மூடிக்கொண்டான் பகவான். நம்மாழ்வார் சுவாமி இதை நன்றாக பொருள் விளங்க, பூமேய செம்மாதை நின்மார்வில் சேர்வித்து பாரிடந்து அம்மா என்னும் குரட் பிரம்மச்சாரியாக மாவலியை குறும்பதக்கிய அரசு வாங்கி என்று பெரியாழ்வார் சாதித்துள்ளது அனைவரும் அறிந்தது. ஆக தாயார் பெருமாளின் திருவார்வில் இருப்பதோடு அன்றி சீதை, ருக்மணி போன்று வேறு அவதாரங்களையும் ஏற்று தோன்றுகின்றனர். வேறொரு வகையாகவும் நாம் நினைவு கூறலாம். வாமன அவதாரத்தில் சொன்னது போன்று நாயகனின் திருமார்பகத்தில் வீற்றிருந்தவன் வாமனனே என்று அவதாரம். மேலே இங்கே கல்யாண உற்சவத்தில் எம்பெருமானுக்கும் பிராட்டிக்கும் உள்ள சேர்த்தியை இங்கே விளக்கும் முகமாக ஆச்சாரியன் செய்து காண்பித்துக் கொண்டிருக்கார். கண்டு ரசிப்போம். यज्ञे अतिरिक्तं कर्मणो यच्च हीनं यज्ञः पर्पाणि प्रतिरन्नेति कल्पयन् स्वाहा कृताहुतिरेतु देवान् यद्वो देवा अतिपादयानि वाचा चित्प्रयतं देवहेडनम् अरायो अस्माकम् अभिदुच्छुनायते अन्यत्रास्मन्मरुतस्तन्निधेतना ततम् आपस्तदुतायते पुनः स्वादिष्ठाधीतिरुचथा यशस्यते अयगं समुद्र उत विश्वभेषजः स्वाहा कृतस्य समुतृप्णुतर्भुवः उद्वयन्तमसस्परी उदुत्यञ्चित्रम् इमं मे वरुण तत्त्वायामि त्वन्नो अग्ने सत्त्वन्नो अग्ने त्वमग्ने अयासि प्रजापते इमं जीवेभ्यः परिधिं दधामि महिषान्नुगादपरो अर्धमेतं शतं जीवन्तु शरदः पुरूचीः तिरो मृत्युं दधतां पर्वतेन इष्टेभ्यः स्वाहा वषडनिष्टेभ्यः स्वाहा भेषजन्दुरिष्ट्यै स्वाहा निष्कृत्यै स्वाहा दौरा अर्ध्यै स्वाहा दैवीभ्यस्तनोभ्यः स्वाहा ऋद्ध्यै स्वाहा समृद्ध्यै स्वाहा यत इन्द्रभयामहे ततो नो अभयं कृधि मघवञ्छग्धितवतन्न ऊतये विद्विषो विमृधो जहि स्वस्तिदा विशस्पतिः वृत्रः विमृधो वशी वृषेन्द्रः पुर एतुनः स्वस्तिदा अभयङ्करः आभिर्गेर्भिर्यदतो न ऊनम् आप्यायय हरिवो वर्धमानः
यदा स्तोतृभ्यो महि गोत्रारुजासि भूयिष्ठभाजो अधते स्याम अनाज्ञातं यदाज्ञातं यज्ञस्य क्रियते मिथु अग्ने तदस्य कल्पय त्वगं हि वेत्थ यथा तथं पुरुषसम्मितो यज्ञः यज्ञः पुरुषसम्मितः अग्ने तदस्य कल्पय त्वगं हि वेत्थ यथा तथं यत्पाकत्रा मनसा दीनदक्षाणा यज्ञस्य मन्वते मर्ता सह अग्निष्टद्धोता क्रतुविद्विजानन् यजिष्ठो देवागं ऋतुषो यजाति यद्देवादेवहेडनम् देवासश्च कृमा वयम् आदित्यास्तस्मा अन्मा मुञ्चत ऋतस्यर्थे नमामुत देवाजीवनकाम्यायत् वाचानृतमोदिमा अग्निर्मा तस्मादेन सह गार्हपत्यः प्रमुञ्चतु दुरितायानि च कर्म करोतु मामनेन सम् ऋतेन द्यावा पृथिवी ऋतेन त्वगं सरस्वती ऋतान्मा मुञ्चतागं हसः यदन्यकृतमारिमा सजातशगुंसादुतवाजामि शगुंसात् ज्यायसः शगुंसादुतवाकनीयसः अनाज्ञातं देवकृतं यदेनः तस्मात् त्वमस्मान् जातवेदो मुमुग्धि यद्वाचायन्मनसा बाहुभ्यामूरुभ्यामष्ठीवद्भ्यां शिष्णैर्यदनृतं च कर्मा वयम् अग्निर्मा तस्मादेन सह यद्धस्ताभ्यां चकरकिल्बिषाणि अक्षाणां वग्धुमुपजिघ्नमानः दूरे पश्याचराष्ट्रभृच्च तान्यप्सरसावनुदत्ता मृणानि अदीव्यन् ऋणं यदहञ्चकार यद्वादा अस्यन् सञ्जगाराजनेभ्यः अग्निर्मा तस्मादेन सह यन्मयि माता गर्भे सति येनश्चकार यत्पिता अग्निर्मा तस्मादेन सह यदा पिपेष मातरं पितरं पुत्रः प्रमुदितोऽधयन् अहिगंसितौ पितरौ मया तत् तदग्ने अनृणो भवामि यदन्तरिक्षं पृथिवीमुतद्यां यन्मातरं पितरं वाजिहिगंसिमा अग्निर्मा तस्मादेन सह यदाशसा निशसा यत्पराशसा यदेनश्च कृमानूतनं यत्पुराणम् अग्निर्मा तस्मादेन सह अतिक्रामामि दुरितं यदेनः जहामि रिप्रं परमे सधस्थे यत्र यन्ति सुकृतो नापि दुष्कृतः तमारोहामि सुकृतान्नुलोकं त्रिते देवा अमृजतैतदेनः त्रित एतन्मनुष्येषु मामृजे ततो मा यदि किञ्चिदानशे अग्निर्मा तस्मादेन सह गार्हपत्यः प्रमुञ्चतु दुरितायानि च कर्मा करोतु मामनेन सम् दिवि जाता अप्सु जाताः या जाता ओषधीभ्यः अथो या अग्निजा आपः तानः शुन्धन्तु शुन्धनीः यदापो नक्तं दुरितं च राम यद्वादिवा नूतनं यत्पुराणं हिरण्यवर्णास्तत उत्पुनीतनः इमं मे वरुण तत्त्वायामि त्वन्नो अग्ने सत्वन्नो अग्ने त्वमग्ने अयासि यत्ते ग्रावुण्णाचिच्छिदुः सोमराजन् प्रियाण्यङ्गानि स्वधिता परोगुंषि तत्सन्धत्स्वाज्येनोतवर्धयस्व अनागसो अधमित्सङ्क्षयेम यत्ते ग्रावा बाहुच्युतो अचुच्यवुः नरो यत्ते दुदुहुर्दक्षिणेन
तत्त आप्यायतान् तत्ते निष्ट्यायतान् देवसोमा यत्ते त्वचं बिभिदुर्यच्छ योनिम् यदा स्थानात् प्रच्युतो वेन सित्मना त्वया तत्सोमगुप्तमस्तु नः सा नः सन्धासत्परमे व्योमन् अहाच्छरीरं पयसा समेत्य अन्यो भवति वर्णो अस्यां तस्मिन् वयमुपहूतास्तव स्मः आनो भज सदसि विश्वरूपे नृचक्षाः सोम उत शुश्रुगस्तु मानो विहासीद्गिर आवृणानः अनागास्तनुवो वावृधानः आनो रूपं वहतु जायमानः उपक्षरन्ति जुह्वो घृतेन प्रियाण्यङ्गानि तव वर्धयन्तीः तस्मै ते सोम नम इद्वषच्च उपमाराजन् सुकृते ह्वयस्व सम्प्राणापानाभ्यागं समुचक्षुषा त्वं सग्श्रोत्रेण गच्छस्व सोमराजन् यत्त आस्थितगं शमुतत्ते अस्तु जानीतान्नः सङ्गमने पथीनाम् एतञ्जानीतात् परमे व्योमन् वृका सधस्थाविदरूपमस्य यदा गच्छात् पथिभिर्देवयानैः इष्टापूर्ते कृणुता दाविरस्मै अरिष्टो राजन्नगदः परेहि नमस्ते अस्तु चक्षसे रघूयते नाकमारोह सह यजमानेन सूर्यं गच्छतात् परमे व्योमन् अभूद्देवः सविता वन्द्यो नुनः इदानीमह्न उपवाच्यो नृभिः पियो रत्ना भजति मानवेभ्यः श्रेष्ठन्नो अत्र द्रविणं यथा दधत् उपनो मित्रावरुणा विहावतम् अन्वादी इध्याथा मिह नः सखाया आदित्यानां प्रसितिर्हेतिः उग्रा शतापाष्ठाघविषा परिणो वृणक्तु आप्यायस्वसन्ते यद्दिदीक्षे मनसा यच्च वाचा यद्वा प्राणैश्चक्षुषा यच्च श्रोत्रेण यद्रेतसा मिथुनेनाप्यात्मना अद्भ्यो लोकादधिरेते ज इन्द्रियं शुक्रादीक्षायै तपसो विमोचनीः आपो विमोक्त्रीर्मयि ते ज इन्द्रियं यदर्चासां नायजुषा पशूनां चर्मन् हविषादिदीक्षे यच्छन्दोभिरोषधीभिर्वनस्पतौ अद्भ्यो लोकादधिरेते ज इन्द्रियं शुक्रादीक्षायै तपसो विमोचनीः आपो विमोक्त्रीर्मयि ते ज इन्द्रियं येन ब्रह्म येन क्षत्रं येनेन्द्राग्नि प्रजापतिः सोमो वरुणो येन राजा विश्वे देवा ऋषयो येन प्राणाः अद्भ्यो लोकादधिरेते ज इन्द्रियं शुक्रादीक्षायै तपसो विमोचनीः आपो विमोक्त्रीर्मयि ते ज इन्द्रियम् अपां पुष्पमस्योषधीनागं रसः सोमस्य प्रियं धाम अग्नेः प्रियतमगं हविस्वाहा अपां पुष्पमस्योषधीनागं रसः सोमस्य प्रियं धाम इन्द्रस्य प्रियतमगं हविस्वाहा अपां पुष्पमस्योषधीनागं रसः सोमस्य प्रियं धाम विश्वेषां
देवानां प्रियतमगं हविस्वाहा वयगं सोमव्रते तव मनस्तनूषु पिप्रतः प्रजावन्तो अशीमहि देवेभ्यः पितृभ्यः स्वाहा सौम्येभ्यः पितृभ्यः स्वाहा कव्येभ्यः पितृभ्यः स्वाहा देवास इहमादयध्वं सौम्यास इहमादयध्वं कव्यास इहमादयध्वम् अनन्तरिताः पितरः सौम्याः सोम पीठात् अपैतु मृत्युरमृतन्न आगन् वैवस्वतो नो अभयं कृणोतु पर्णं वनस्पतेरिव अभिनश्यीयतागं रयिः सचतान्नश्यचीपतिः ॐ संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लृप्तं क्लृप्तं श्रेयो वसीय आयत्सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्व नातपग्स्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः లక్ష్మీ కళ్యాణము లీలతో పాడెదమిదనేము లక్ష్మీ కళ్యాణము లీలతో పాడెదమిదనేము లక్ష్మీనారాయణులే లలనయు నీవును లక్ష్మీ కళ్యాణము లీలతో పాడెదమిదనేము లక్ష్మీనారాయణులే లలనయు నీవును లక్ష్మీ కళ్యాణము లీలతో పాడెదమిదనేము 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 రిమపమప పనిపమప రిమపమప పనిపమప చూపులు చూపులు మీకు సూసకము బాసికము ఊపచన్ను గుప్పలివి భూజగుండలు చూపులు చూపులు మీకు సూసకము బాసికము ఊపచన్ను గుప్పలివి భూజగుండలు తీపుల మోవితేనెలు తీరని మధుపర్కములు తీపుల మోవితేనెలు తీరని మధుపర్కములు దాపుగా పెండ్లి ఆడరయ్యా తగుదగు మీకును లక్ష్మీ కళ్యాణము లీలతో పాడెదమిదనేము లక్ష్మీనారాయణులే లలనయు నీవును లక్ష్మీ కళ్యాణ
పాడెదమిదనేము పాడెదమిదనేము ఇద్దరికి మదన మంత్రములు మేటి తలబాలు మీలో మించు నవ్వులు మాటలు మీకిద్దరికి మదన మంత్రములు మేటి తలబాలు మీలో మించు నవ్వులు కాటమై పులకలు కప్పుర వసంతాలు ఘాటమైన పులకలు కప్పుర వసంతాలు నీటున పెండ్లి ఆడరయ్యా నెరవేరే మీకును లక్ష్మి కళ్యాణము లీలతో పాడెదమిదనేము లక్ష్మీనారాయణులే లలనయు నీవును లక్ష్మీ కళ్యాణము లీలతో పాడెదమిదనేము పాడెదమిదనేము కౌగిలి మీకు కందువ పెండ్లి చవికే పాగిన కోరికలే పావకోళ్ళు కౌగిలి మీకు కందువ పెండ్లి చవికే साङ्ग्रहण्येष्ट्यायजते इमान् जनतागं सङ्गृह्णानीति द्वादशारत्नीरशना भवति द्वादशमासा संवत्सरः संवत्सरमेवावरुन्धे मौञ्जी भवति ऊर्ग्वै मुञ्जाः ऊर्जमेवावरुन्धे चित्रानक्षत्रं भवति चित्रं वा एतत्कर्म यदश्वमेधः समृद्ध्यै पुण्यनामदेवयजनमध्यवस्यति
पुण्यामेव तेन कीर्तिमभिजयति अपदाति नृत्विजः समावहन्त्यासु ब्रह्मण्यायाः सुवर्गस्य लोकस्य समष्ट्यै केशश्मश्रुवपते नखानि निकृन्तते दतो धावते स्नाति अहतं वासः परिधत्ते पाप्मनोपहत्यै पाचं यत्त्वोपवसति सुवर्गस्य लोकस्य गुप्त्यै रात्रिञ्जागरयन्त आसते सुवर्गस्य लोकस्य समष्ट्यै चतुष्टय्य आपो भवन्ति चतुष्षफो वा अश्वः प्राजापत्यः समृद्ध्यै तादिग्भ्यः समाभृता भवन्ति दिक्षु वा आपः अन्नं वा आपः अद्भ्यो वा अन्नं जायते यदेवाद्भ्योऽन्नं जायते तदवरुन्धे तासु ब्रह्मोदनं पचति रेत एव तद्दधाति चतुःशरावो भवति दिक्ष्वेव प्रतितिष्ठति उभयतो रुक्मौ भवतः उभयत एवास्मिन् रुचं दधाति उद्धरति श्रुतत्वाय सर्पिष्वा अन्भवति मेध्यत्वाय चत्वार आरुषेयाः प्राश्न्यन्ति दिशामेव ज्योतिषि जुहोति चत्वारि हिरण्यानि ददाति दिशामेव ज्योतिगृह्यवरुन्धे यदाज्यमुच्छिष्यते तस्मिन् रशनान्युनत्ति प्रजापतिर्वा ओदनः रेत आज्यम् यदाज्ये रशनान्युनत्ति प्रजापतिमेव रेतसा समर्थयति दर्भमयी रशना भवति बहुवा एष कुचरो मेध्यमुपगच्छति यदश्वः पवित्रं वै दर्भाः यद्दर्भमयी रशना भवति पुनात्येवैनं पूतमेनं मेध्यमालभते अश्वस्य वा आलब्धस्य महिमोदक्रामत् अश्वस्य वा आलब्धस्य महिमोदक्रामत् समहर्त्विजः प्राविशत् तन्महर्त्विजां महर्त्विक्त्वं यन्महर्त्विजः प्राश्न्यन्ति महिमानमेवास्मिन् तद्दधति अश्वस्य वा आलब्धस्य रेत उदक्रामत् तत्सुवर्णगं हिरण्यमभवत् यत्सुवर्णगं हिरण्यं ददाति रेत एव तद्दधाति ओदने ददाति रेतो वा ओदनः रेतो हिरण्यं रेतसैवास्मिन् रेतो दधाति ॐ यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्पं वै पूर्णाहुतिः सर्पमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा। భాగ్యంబు దేవర
నీ పాదంబులానా వనిత భాగ్యంబు దేవర చిత్తము మాకు పని కాదు ఇంక నీ పాదంబులానా అడపంబు సతి వీడేమవతరింపు మటంచు అడరి కపురపు పలుకందియగా అడపంబు సతి వీడేమవతరింపు మటంచు అడరి కపురపు పలుకందియగా కడకంట చూడదిదే కాతాళము మరపు కడకంట చూడదిదే కాతాళము మరపు పడతి ఇప్పుడు నీ పాదంబులానా వనిత భాగ్యంబు దేవర చిత్తము మాకు పని కాదు ఇంక నీ పాదంబులానా ఆలవటము విసరు అతివలను వలదనదు పాలిండ్లపై కొంగు పచరించదు ఆలవట్టము విసరు అతివలను వలదనదు పాలిండ్లపై కొంగు పచరించదు ఏ లాఘవును వెంకటేశ నీవి పొడితే ఏ లాఘవును వెంకటేశ నీవి పొడితే పాలించకున్న నీ పాదంబులానా వనిత భాగ్యంబు దేవర చిత్తము మాకు పని కాదు ఇంక నీ పాదంబులానా వనిత భాగ్యంబు దేవర చిత్తము మాకు పని కాదు ఇంక నీ పాదంబులానా विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ